आपाधानलभस्तलान्धगुणब्रह्माण्डमाविस्फुरते ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुबान्धामृतैः हस्तोजाभृतमेकमीशमनिशं रुद्रामवाकाञ्जलम् ध्यायेद्धीरमर्धागलितसुगला दण्डगोदण्डहस्ताः प्रेक्षार्द्राक्षमाला प्रकटतिरुपमा सम्भवा मूर्तिवेदा रुद्रासी रुद्रसूक्तप्रकटतिरुपमा न प्रयच्छन्दुसौख्यम् ॐ संसर्प्यो वसर्पजनीलग्रीवो विलोहितः उदयं गोदाहस्तुभयोरात्रियोज्याम् यास्तोनश्रवणाभवान् विज्जन्ननः कपर्धिनादसंयो भागबाहुं सुतम् अनेसङ्गस्येडवहाभुरस्य निषङ्गतिः आदेहेतुर्मे दुष्टमहस्ते बभूव देदमुः प्रास्मान् विश्वामुदते नमो बाहुभ्यां धवदन्वने परिदेरन्दनो हेतिरस्मान् गुणक्त विश्वतः अधोयुष्टवारे अस्मिन् विदेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्धकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय कक्षानां पतये नमो नमो भुवन्तये वा त्रिवस्कृतायोषधीनां पतये नमो नमः उच्चैर्घोषायभ्यश्च वो नमो नमोऽस्यभ्यः पितृभ्यश्च वो नमो नमः शीरेभ्यश्च गानेभ्यश्च वो नमो नमः शपभ्यो जागृभ्यश्च वो नमो नमस्तिष्ठभ्यो यावद्भ्यश्च वो नमो नमः सभाभ्यश्च पदिभ्यश्च वो नमो नमः स्वेभ्यो स्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये नमो नीलग्रीवाय च दिगण्डागिरिशाय च विभृष्टाय च नमो श्रीदुष्टमाय सेठुपदे नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्णीयते च नमो वृद्धाय च वृद्धने च नमो हग्र्याय च सुतमाय च नमः आतवे च अधिराय च नमः शीघ्र्याय च शीघ्राय च नमो ऊर्याय च नमोदगण्याय च बुद्धियाय च नमः सोऽध्याय च प्रतिसर्गाय च नमो याम्याय दक्षिण्याय च नमः वर्याय च रम्याय च नमः श्लोक्याय च अवधान्याय च नमो रम्याय च सख्याय च नमः श्रवाय च प्रतिश्रवाय च नमः सुषेणाय च सुरधाय च नमः शूराय च अवगन्धते च नमो मर्मिने च वरोधिने च ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च नमः संघाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो अङ्ग्रे गहनीयते च नमो नमः पार्याय च च नमः प्रेम्याय च नमः गत्याय च प्रवाह्याय च नमः हिरण्याय च प्रवत्याय यं मे हस्तो भगवान् निजं मे भगवत्तरः यं मे विश्वमेः रजोऽयं शिवाभिदर्शनः देवे सहस्रमजदम्बाधा मृत्योर्मर्त्याय हन्तवे ताणयज्ञस्य मायिहा सर्वान्नवयजामहे मे स्वाहा ॐ नमो भगवते सदाशिवाय श्रीरुद्राय विष्णवे मृत्युर्मे पाहि प्राणमहं ग्रन्थिरसुरुद्रो वा विशान्तकः तेनाह्नेनाहत्वा विश्वा नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ शान्तिः विष्णो ततो रथेमा वर्धन्तु भाङ्गिरः ब्रह्मेर्वाजेभिरागतम् आजश्च मे प्रसवश्च मे प्रजतिश्च मे प्रसुतश्च मे ऋतुश्च मे विश्वञ्च मे महश्च मे संविश्च मे ध्यात्वञ्च मे सोश्च मे प्रसोश्च मे शीलञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादश्च मे दीर्घायुक्तञ्च मे विप्रगुणञ्च मे ऊर्च्च मे सोमृता च मे भगश्च मे रसश्च मे घृतञ्च मे
मधुगमे सद्भुश्चमे सबूभुश्चमे दृढुश्चमे वृष्टिश्चमे जैप्यङ्गमाश्चमे विभुजमे प्रभुजमे भगुजमे भूमिश्चमे पूर्णञ्जमे चमे अग्निश्चमे घर्मश्चमे हर्कश्चमे सूर्यश्चमे प्राणश्चमे स्वमेधश्चमे पृथिवीचमे दिभिश्चमे दिभिश्चमे ध्वौश्चमे सत्वरे रङ्गुणयो दिशश्चमे यज्ञेन कल्पनादने तपश्चमे ऋतुश्चमे मृदञ्जमे होरात्रियोः वृष्ट्या बृहत्प्रदन्धरे जमे यज्ञेनायि पशूनां भूयासं प्राणापानो मृत्योर्मावादं प्राणापानं मामाहादिष्टं मधुमनुष्ये मधुजनिष्ये मधुभक्ष्यामि मधुपदिष्यामि मधुमदीं देवेभ्यो राजविद्यासकं शुश्रूषेण्याहं मनुष्येभ्यस्तम्मा देवाः वन्दु शोभायै पितरोऽनुमधन्तु ॐ शान्तिः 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 तच्छयोरागणि ॐ शान्तिः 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 ॐ जातवेदसे सुनवामसोमराति यतो निजहादिमग्रभक्तिशम्भुवेम परमान् दस्ताद् सनः परिणतति सद्भवेन्द्ररत्नां मनुसुन्दरेणां नागस्य वृत्तमपि संवदामो वैष्णवीं हिरण्यगर्भां हरिणीं सुवर्णरजतस्रजां शान्तिः शान्तिः मनोन्मनाय नमः हिरण्यवात्रं संवत्सरस्यायतनं आयतनवान् भवति आभो वै संवत्सरस्यायतनं उत्तरजनगरं प्रसादतगरं 5 निमिषं